आपका शत्रु जहां कहीं भी होगा वहीं नष्ट हो जाएगा, क्योंकि भगवान शिव का रौद्र और न्यायकारी रूप काल भैरव आपके उन सभी दुष्ट शत्रुओं को चुन चुन कर नष्ट कर देंगे। जो शत्रु आपसे छल कपट करके आपको हानि पहुंचा रहा है, आपको नष्ट करने की योजना बना रहा है, आपके विरुद्ध षड्यंत्र रच रहा है, आपकी उन्नति रोकने का प्रयास कर रहा है या आपके खिलाफ जादू टोना नकारात्मक ऊर्जा का प्रयोग कर रहा है, इस मंत्र के प्रभाव से उनके कुविचार स्वयं उनके विनाश का कारण बन जाएगा। वैसे सभी दुष्ट शत्रुओं के लिए काल भैरव का यह मंत्र काल साबित हो जाएगा। भक्तों, आपका दुष्ट शत्रु चाहे जहां भी रहेगा, काल भैरव उसे वहीं नष्ट कर देंगे, क्योंकि शास्त्रों में वर्णित है कि जो भी व्यक्ति इस दिव्य मंत्र का जाप करेंगे या मंत्र उच्चारण पाठ को श्रवण करेंगे, उनका शत्रु स्वतः समाप्त हो जाएगा। अगर आप भी इस मंत्र उच्चारण पाठ में शामिल होकर जीवन भर शत्रु बाधा से मुक्त रहने के साथ साथ सभी सुखों से परिपूर्ण रहना चाहते हैं, तो मंत्र उच्चारण पाठ को सुनते समय जीवन भर शत्रु बाधा से मुक्त रखने और सभी मनोकामनाओं को पूर्ण करने की विनती भगवान भैरव से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार सुने और कमेंट में जय महाकाल जरूर लिखें। भगवान भैरव आपके सभी दुष्ट शत्रुओं को नष्ट करके आपकी सभी मनोकामनाओं की पूर्ति करना प्रारंभ कर देंगे भक्तों, क्योंकि ये बहुत ही प्रभावशाली और अत्यंत चमत्कारी मंत्र है। सच्ची श्रद्धा भाव से पूरा श्रवण करें। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा, संहारो भैरवः पायादि सान्यां च महेश्वरः, उधर्वं पातु विधाता च पाताले नन्दको विभो, सधो जातस्तु मापायात् सर्वतो देवसेवितः। ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा, संहारो भैरवः पायादि सान्यां च महेश्वरः, उधर्वं पातु विधाता च पाताले नन्दको विभो, सधो जातस्तु मापायात् सर्वतो देवसेवितः। ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा, संहारो भैरवः पायादि सान्यां च महेश्वरः, उधर्वं पातु विधाता च पाताले नन्दको विभो, सधो जातस्तु मापायात् सर्वतो देवसेवितः। ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा, संहारो भैरवः पायादि सान्यां च महेश्वरः, उधर्वं पातु विधाता च पाताले नन्दको विभो, सधो जातस्तु मापायात् सर्वतो देवसेवितः। ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा, संहारो भैरवः पायादि सान्यां च महेश्वरः, उधर्वं पातु विधाता च पाताले नन्दको विभो, सधो जातस्तु मापायात् सर्वतो देवसेवितः। ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा, संहारो भैरवः पायादि सान्यां च महेश्वरः, उधर्वं पातु विधाता च पाताले नन्दको विभो, सधो जातस्तु मापायात् सर्वतो देवसेवितः। ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा।
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादीशान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभो सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा
भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहारो भैरवः पायादि सान्यां च महेश्वरः उधर्वं पातु विधाता च पाताले नन्दको विभुः सधो जातस्तु मापायात् सर्वतो देवसेवितः ॐ भं भैरवाय क्लीं क्लीं दुर्जन विनाशाय शत्रुनाशाय फट् स्वाहा। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए भगवान पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर इस मंत्र उच्चारण पाठ को पूरा जरूर सुनें। भगवान भैरव आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगे भक्त।